हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे கேக்குறதா? கேக்குறது ஜி. சரி. நல்லா கேக்குது. ஆ. यस्य चैतन्यमात्रेण स्फुरन् विश्वयमेव हि वाचश्चतुर्विधाः पुंसां भावये तं महेश्वरम् वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि त्रयं बालानां सुखबोधाय पाणिनीयमतेन हि क्रियते प्रेमिकेन्द्रेण शब्दरूपनिरूपणम्। हा, तत्रैव तत्रैव तदा तदेव। राधेति नाम्नः श्रवणेन केवलं स्तम्भश्च कम्पस्वरभङ्ग एव च मुखे विकारः पुलकोद्गमस्ततः बभूव चाश्रु प्रसरोऽपि वै हरेः। भावे इति पाणिनिः सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोः घन प्रत्ययस्य अयं घन प्रत्ययः कृत् प्रत्ययः। अयं घन प्रत्ययः कदा वक्तव्यः इत्यत्रैव कौमुदी पंक्तिः अत्र समुदाहृता अस्माकम् आचार्यवर्यैः। भावे इति धातुः पाणिनीय व्याकरणे भावः इति शब्दः द्वयोरर्थयोः प्रयुज्यते। साध्यावस्थापन्नो भावः सिद्धावस्थापन्नो भावः इति। तत्र साध्यावस्थापन्नो भाव एव तिङ् तिङन्तः यः प्रयोगः स एव साध्यावस्था भावः क्रियते। हम्म? नाम पचति इत्यत्रैव तिङन्तः तिङन्तः शब्दाः ये भवन्ति तिङन्ताः शब्दाः ये भवन्ति ते सर्वेपि साध्यावस्थापन्नाः भावः साध्यावस्थापन्नो भावः। नाम अत्र इदं कथं ज्ञातव्यम् इत्युक्तौ पचति इत्यत्र पाकक्रिया अत्र साध्यत्वेन प्रतीयते अर्थात् पाकक्रिया अधुनैव सम्पद्यते पचति इत्यनेन तत्र पाकसिद्धो वा சமைக்கிறான்னு சொல்லும் பொழுது சமையல் ஏற்கனவே சித்தமாயிடுதா என்ன? அப்ப அत्र प्रतीयमानः यः भावः सः साध्यावस्थापन्नो भावः। अत्र भावः नाम एक्शन क्रिया इत्यस्मिन् अर्थे भावः इति प्रयुक्तः। सावधानतया शृण्वन्तु सुलभतया अवगन्तुं शक्यते। धातवः ये ये भवन्ति तत्र सर्वेष्वपि धातुषु ये ये अर्थाः भवन्ति ते सर्वेपि अर्थाः साध्यावस्थापन्न भावाधारिताः। करोति इत्युक्तौ तत्र कर्म क्रियमाणमस्ति न तु कृतं। पचति इत्युक्तौ पाकः अधुनैव क्रियते इति भावः। तद्भिन्नमस्ति सिद्धावस्थापन्नो भावः। सिद्धावस्थोपन्नो भावः इत्युक्तौ साध्यावस्था आपन्न भावात् भिन्नः अर्थात् सिद्धः। स एव सिद्धावस्थापन्ना भाव एव घन प्रभृतिभिः कृत् प्रत्ययैः उच्यते। यथा साध्यावस्थापन्ना भावः तिङ् प्रत्ययैः उच्यते
इमन्त प्रत्ययैः उच्यते तिङ् प्रत्ययैरुच्यते तद्वदेव सिद्धावस्थापन्नः भावः सः घन् प्रभृतिभिः कृत् प्रत्ययैः उच्यते। अतः कृत् प्रत्ययैः यः उच्यते भावः स एव भाव आक्षन् भावो नाम कर्म तदेव क्रिया। पचति इत्यत्र क्रिया, पाकः इत्यत्रापि क्रिया, परन्तु पाकः इत्यत्र सः पाकः सिद्धः, पचति इत्यत्र पाकः अधुनैव साध्यते। स्पष्टं स्पष्टम् एवं सम्यक्। अत्र एवमुच्यते सिद्धावस्थापन्ने धात्वर्थे वाच्ये तदेव उक्तम् कौमुदीकारैः। अधुना सिद्धावस्थापन्नो भावो नाम कः इति स्पष्टतया अस्माभिः ज्ञातः। भर्तृहरिणा अपि स्वकीये ग्रन्थे एवमुच्यते अभिधानं तु यत्तत्र साध्यत्वेन प्रतीयते सिद्धत्वेन तु यत्तत्र तद्द्रव्यमिति कथ्यते। अतः अत्र सिद्धावस्थापन्ने भावे या क्रिया उक्ता सा क्रिया द्रव्यम् इति स्वीकुर्वन्ति वैयाकरणयः। द्रव्यमिति स्वीकुर्वन्ति, पदार्थमिति स्वीकुर्वन्ति। भोजनम् इत्युक्तौ भुज्यते इति भोजनमेव। भोजनम् इत्युक्तौ अयं पदार्थः द्रव्यम्। जलम् इत्युक्तौ द्रव्यम्। घन् प्रत्ययान्तेन निष्पन्नाः इमे सर्वेपि शब्दाः। अतः इतोपि साध्यावस्था इत्युक्तौ प्रोसेस्, சித்தாவஸ்தா இத்தியுக்தோ ஆல்ரெடி ப்ராசஸ்டு இல்லையா? அவ்வளவுதான் அதனுடைய இது. பெரிய விசாரம் இருக்கு இங்க. நமக்கு இவ்வளவு நமக்கு தெரிஞ்சுட்டா போதும். சித்தாவஸ்தம்னா நமக்கு ஆல்ரெடி இட் இஸ் the task is already accomplished. சமையல் ஆயிடுது, பாகா சித்தா, சமையல் ஆயிடுது. அப்போ இந்த இடத்துல தாத்வர்த்தம் நம்ம சொல்லணும்னு நினைக்கிறோம். தாத்வர்த்தத்தை சொல்லணும்னு நினைக்கும் பொழுது already the task, the cooking task is accomplished. So that's where we say the lunch is ready, the dinner is ready. This is what we say. Yeah, this is how we say it. The lunch is ready, the dinner is ready. Paka siddha. அப்போ அந்த கர்மா சித்தாவஸ்தத்தை அடைஞ்சுடுது. அப்போ சித்தாவஸ்தா பண்ணே धातोः अर्थे वाच्ये सति यः धातुः उच्यते तस्य धातोः घन् प्रत्ययः स्यात्। यः कोऽपि वा अयं धातुर्भवतु, अत्र उदाहरणीयम् इत्यतः एव अत्र नाम पच धातुः मया अत्र उदाहृतः। यः कोऽपि वा धातुर्भवतु तस्य यस्य कस्यापि धातोः सिद्धावस्थापन्नतां वक्तुकामाः यदि वयं भवेम चेत् तर्हि तत्र तस्य धातोः यः अर्थः भवति सः अर्थः तस्मिन् अर्थे सिद्धावस्थापन्ने तस्य धातोः घन् प्रत्ययः भवति। अत्र पचति इति धातुः। अत्र यः पाकक्रिया क्रियते, यतोहि अत्र पचति इत्यनेन तत्र स्थाल्याः अधिश्रयणम् एवं तण्डुलानां च अधिश्रयणं तीर्थानां च मिश्रणम् एतत् सर्वम् अस्माभिः क्रियते। पचति इत्यनेन तत्र नाम बह्व्यः क्रियाः सम्भवन्ति. சமையல்னு சொன்னா பதார்த்தங்களை விட்டுடுங்க, பட் ஆனா சாதம் வைக்கிறதுக்கு எவ்வளவு இருக்கு. அரிசி வேணும், அதுல ஜலம் விடணும், அந்த குக்கரை எடுத்து அதுல அடுப்புல வைக்கணும் இல்லையா? இதெல்லாம் சேர்ந்துதானே பச்சத்தி. அப்போ பச்சத்திங்கும் பொழுது சமைச்சுட்டு இருக்கானா என்ன சமைக்கிற சாதம் வைக்கிறியா, சாம்பாரா, இட்லியா, தோசையா கேட்கணும் இல்லையோ? சமையல் ஆயிடுது அப்படின்னா அப்போ சமையல் சித்தம் ஆயிடுதுன்னு அர்த்தம். அங்க கர்மா ஆல்ரெடி, the action is already processed, the action is already accomplished. சோ அந்த இடத்துல நம்ம நமக்கு
இப்ப என்ன பதார்த்தம் அப்படின்னா சமையல் பண்ணிட்டு இருக்கா அப்படிங்கும் பொழுது அந்த சமையல்ல என்ன ஆயிட்டு இருக்கு எனக்கு பசிக்கிறது அப்படிங்கிற விவக்ஷா வரும். சமையல் ஆகி முடிச்சாச்சுன்னா போய் பார்க்க போறோம், நமக்கு என்ன ரெடியா இருக்கு பார்க்க போறோம், சாப்பிட போறோம். அப்போ அதுதானே சித்தாவஸ்தா நம்ம சொல்றது. இப்போ சித்தாவஸ்தா பண்ணி தாத்வர்த்தே வாச்சியே தாத்வர்த்த சொல்லணும்னு நினைக்கும் பொழுது தாத்தோ கன் பிரத்யஸ்யாது. அப்போ தாத்துக்கு கன் அப்படிங்கிற பிரத்யம் வரும். अत्र पश्यन्तु उदाहरणे राधेति नाम्ना श्रवणेन केवलं स्तम्भः स्तम्भते इति धातुः प्रतिष्ठम्भनम् इत्यर्थः स्टाच्यू स्टैंडिंग लाइक अ स्टाच्यू स्तम्भति इत्युक्तौ ही इज स्टैंडिंग लाइक अ स्टाच्यू तूण मारि निक्करान ही इज स्टैंडिंग लाइक अ पिल्लर स्तम्भति इत्युक्तौ ही इज स्टैंडिंग लाइक अ पिल्लर ஸ்தம்பா அப்படின்னா அந்த சித்தாவஸ்தையை அடைஞ்சு அந்த அந்த அடைஞ்ச நிலை ஸ்தம்பா. கம்பஹ கம்பதே இது கம்பஹ நடுக்கம் நடுங்குகிறான் நடுக்கம் நடுக்கம்னு சொல்லும் பொழுது கம்பஹான்னு வரும். स्वरभङ्गः स्वरस्य भङ्गः स्वरभङ्गः स्वरः भज्यते इति स्वरभङ्गः. मुखे विकारः विकरोति इति विकारः. पुलकानाम् उद्गमः उद्गच्छन्ति पुलकानि उद्गच्छन्ति इति. अश्रुप्रसरः अश्रूणि प्रसरन्ति इति अश्रुप्रसरः. अश्रूणां प्रसरः अश्रुप्रसरः अश्रुप्रसरः. अत्र सर्वत्र पश्यन्तु स्तम्भः कम्पः स्वरभङ्गः विकारः पुलकोत्तमः अश्रुप्रसरः. अत्र ये भावाः उक्ताः ते सर्वेपि भावाः सिद्धावस्थापन्नाः. अर्थात् भावाः इत्युक्तौ क्रियाः. अत्र बहवः धातवः प्रयुक्ताः. स्तम्भ धातुः कम्प धातुः एवं विपूर्वकात् डुक्रिञ्चकरणे धातुः उत्पूर्वकात् दम्लु धातुः सरगतौ इति धातुः एवं बहवः धातवः अत्र प्रयुक्ताः. एतेषां सर्वेषाम् अपि धातूनां ये ये अर्थाः भवन्ति ते सर्वेपि अर्थाः यदा सिद्धावस्थापन्नाः तदा एतेषां सर्वेषां धातूनां घन् प्रत्ययः अत्र प्रोक्तः. उदाहरणं स्पष्टं बभूवचाश्रु प्रसरोपि वैहरे. नाम सुलभतया ज्ञातव्यं चेत् व्याकरणं कथं भवति इत्युक्तौ we already know the answer but we have to know the prakriya here. நமக்கு ஏற்கனவே எல்லா பதில் தெரியும். பட் இந்த பதில் எப்படி வந்தது, அதுக்கு என்னென்ன சூத்திரங்கள், இதுக்கு என்னென்ன ரூல்ஸ் அண்ட் ரெகுலேஷன், அதுக்கு என்ன ஃபார்முலா, அந்த ஃபார்முலா தெரிஞ்சுக்கிறது தான் வியாக்கரணம். அதனால நமக்கு இந்த சாகாம்பை ஸ்தம்பா கம்பா ஸ்வரபங்கா விகாரா இந்த சப்தங்கள்லாம் நமக்கு பரிச்சயமான சப்தங்கள். பட் எப்படி வருது, அது சித்தாவஸ்தாபன்னம். அப்போ நமக்கு என்ன கிருதந்தமான சப்தங்களா வந்துருச்சுன்னா சித்தாவஸ்தம் நினைச்சுக்கணும். அந்த பாவம் சித்தாவஸ்தமா ஆயிடுச்சு. கிரியையா வந்து அதாவது தாத்துவா வந்துருச்சு. ஸ்தம்பதி கம்பதே ஸ்வரஹா பஜ்யதே புலகானி உத்கச்சந்தி அஸ்ரூணி பிரசரந்தி இப்படி வந்துருச்சு அப்படின்னு சொன்னா சாத்தியாவஸ்தாபன்னோ பாவா அப்படின்னு புரிஞ்சுக்கும். सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोः घन् प्रत्ययः स्यात्. कर्ता सर्वस्य लोकस्य हर्ता भारस्य चक्षितेः धर्ता गोवर्धनाद्रेश्च भर्ता भैष्मीपतिः मम सद्यः कल्याणकर्तृस्याते कन्यकाणां निदर्शनम् धात्रीं तां कामितार्थानां वन्दे कात्यायनीमहम्. कर्ता सर्वस्य लोकस्य कर्ता सर्वमिदं जगत् करोति इति. सर्वमिदं जगत् सर्वममं लोकं भगवान् करोति इति कर्ता. हर्ता भारस्य च क्षुतेः भारस्य च हर्ता. भूमेः भारावतरणायान्ये भुवो नावैवो दधौ श्रीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्चितः कुन्तिस्तुतौ एवं वर्णितः खलु. अतः कृष्णावतारः भूभार अपनयनार्थमेव. अतः क्षितेः भारस्य हर्ता गोवर्धनाद्रेश्च धर्ता.
धर्ता उच्चिलीन्द्रिभिः सप्त दिनानि सप्त वर्षो महीध्रम् अनघैककरे सलीलम्। साक्षात् भागवते एवं दत्ता एवं नाम अस्मद्गुरूणां ग्रन्थाः सर्वेपि श्रीमद्भागवतग्रन्थाधारेणैव रचिताः। सः सर्वत्र एवं भागवतश्लोकम् उदाहर्तुं शक्यम्। धर्ता गोवर्धनाद्रेश्च भर्ता भैष्मीपतिः मम मम भर्ता सम्र வைஷ்மிபதி भैष्मी வைஷ்மிபதிங்கிறது ருக்மிணியை சொல்றதா? भैष्म्याः पतिः भैष्मीपतिः मम भर्ता। भर्ता इत्युक्तौ नाम अत्र यदि काचन सखी एवं वदति चेत् तर्हि तस्याः कृते भर्ता इत्युक्तौ पतिः। अस्मत् कृते मम पतिः इति यदि वयं वदामश्चेत् तर्हि अस्माकं कृते अयं संरक्षकः भरति इति भर्ता तावत्। अस्तु अत्र एवं सद्यः कल्याणकर्तृ तत् नपुंसकलिङ्गप्रयोगः कर्ता सर्वस्य लोकस्य। तृच् तृच् इति कश्चन गत्प्रत्ययः नुवुल् तृचौ इति सूत्रमस्ति। नुवुल् तृचौ नुवुल् टवर्ग पञ्चमः नकारः नुवुल् तृचौ इति सूत्रमस्ति। तत्र तृच् प्रत्ययः सर्वेभ्यः धातुभ्यः परं विधीयते। करोति इत्यस्मिन् अर्थे तृच् प्रत्ययः कर्ता इति। यदा अयं तृच् प्रत्ययः प्रयुज्यते तदा तृच् प्रत्ययात् परं विधीयमानानां सर्वेषामपि शब्दानां कर्मण्यर्थे षष्ठी स्यात्। कर्तृकर्मणोः कृति इति सूत्रात् कृत्प्रत्यये सति कर्तृपदस्य च नाम कर्तृपदात् एवं कर्मपदात् कर्तृकर्मणोः कृति इति सूत्रेण अत्र नाम कर्ता इति तृच् अतः तृच् प्रत्ययः इति न वक्तव्यं यतोहि अयं कृत् प्रत्ययः एव। कृति इत्युक्तत्वात् अत्र षष्ठी विभक्तिः प्रयुक्ता कर्ता सर्वस्य लोकस्य। कस्मिन् अर्थे इत्युक्तौ कर्मण्यर्थे कर्मण्यर्थे षष्ठी चार्ज् ओरे कर्मण्यर्थे सति का विभक्तिर्भवति शब्दानां कर्मार्थत्वे सति विभक्तिः का भवति? द्वितीया हा द्वितीया कर्मणि द्वितीया एवं कर्मणि द्वितीया इति। यदि अत्र सर्वस्य लोकस्य कर्ता इत्यत्र सर्वं लोकं करोति इत्यस्मिन् अर्थे प्रयुक्तः स्यात् चेत् तर्हि अयं प्रयोगः तर्हि सर्वस्य लोकस्य इति शब्दस्य नाम शब्दद्वयस्य कर्मण्यर्थत्वे सति कर्मणि द्वितीया इत्यनेन द्वितीया एव खलु अत्र भाव्या द्वितीया एव खलु अत्र भाव्यं। परन्तु द्वितीयां बाधित्वा अत्र षष्ठी प्रवृत्ता केन सूत्रेण इत्युक्तौ कर्तृकर्मणोः कृति इति। यदा कृदन्तशब्दाः भवन्ति तेभ्यः परं यदि कर्तृशब्दो नाम कर्तृत्वं नाम कर्मार्थत्वं वा कर्तृर्थत्वं वा भवति चेत् तदा तेषां सर्वेषां षष्ठी स्यात्। परन्तु अर्थः कर्मण्येव अर्थः न भिद्यते विभक्तिरेव भिद्यते। नाम இந்த அதாதோ பிரம்ம ஜிக்ஞாசா இந்த இடங்கள்லாம் இருக்கு பத்தியா அங்கெல்லாம் கர்மணி ஷஷ்டின்னே சொல்லுவா. கர்மணி ஷஷ்டி பிரம்ம ஜிக்ஞாசா அப்படின்னு சொன்னா ब्रह्मणः जिज्ञासा ब्रह्म जिज्ञासा इति समासः। यदि अत्र शेषे षष्ठी शेषे इत्यनेन यदि शेषः इत्युक्तौ सम्बन्धः इत्यर्थः यदि शेषत्वेन सम्बन्धत्वेन यदि अत्र अर्थः गृह्यते चेत् ब्रह्मणः जिज्ञासा इत्यत्र प्रकरणे तर्हि ब्रह्मणः जिज्ञासा इत्युक्तौ जिज्ञासा एवं ब्रह्म अनयोर्मध्ये कश्चन सम्बन्धः भवति। तर्हि जिज्ञासा इत्युक्तौ ज्ञातुमिच्छा जिज्ञासा इयं जिज्ञासा कस्य भवति इति आकाङ्क्षाया ब्रह्मणः इति सम्बन्धत्वात् षष्ट्याः
ब्रह्मणः जिज्ञासा अस्ति इत्युक्तौ परमेश्वर एव भगवान् एव कञ्चन विषयं ज्ञातुमिच्छति इति अर्थः स्यात्। तथा वा तत्र अस्माकमेव खलु जिज्ञासा, वयमेव खलु परमात्मानं परं ब्रह्म ज्ञातुमिच्छामः, न तु परमेश्वरः किं ज्ञातुमिच्छति। यथा तस्य जिज्ञासा एव न भवति। अत एव अत्र एवमुच्यते ब्रह्मणः जिज्ञासा इत्यदि यद्यपि विग्रहकाले ब्रह्मशब्दस्य षष्ट्यन्तत्वम् अस्माभिः उच्यते, तथापि तत् षष्ट्यन्तत्वं कर्मार्थे भवति न तु सम्बन्धार्थे। तद्वदेव सर्वत्र। यतोहि तत्र कथम् इत्युक्तौ कर्तृकर्मणोः कृति इत्यनेन जिज्ञासा इति अयं कृदन्तशब्दः, ज्ञातुम् इच्छा इत्यनेन अजादितः स्टाप् इत्यनेन अयं स्त्रीलिङ्गः भवति। स्त्रीलिङ्गे सत्यपि तस्य कृदन्तत्वमस्ति। अतः तत्र तस्य अत्र ब्रह्म इति पदस्य कर्तृत्वमस्ति। कर्तृत्वमस्ति इत्यनेन तस्य षष्ट्यन्तत्वम् ब्रह्म नाम समासे सति ब्रह्मणः जिज्ञासा ब्रह्म जिज्ञासा समस्तमिदं पदम्। तद्वदेव अत्र सर्वस्य लोकस्य कर्ता इदं सर्वम् अमुं सर्वं लोकम् अयं भगवान् करोति इत्यनेन अत्र सर्वस्य लोकस्य इति शब्दस्य कर्मार्थत्वेपि तस्य षष्ट्यन्तत्वम् कृदन्तपदे परे सति। अत्र कर्ता इति कृदन्तपदम्, तस्मिन् परे इत्युक्तौ अत्र श्लोके पूर्वमेव अस्ति इति न पृच्छन्तु। परत्वम् इत्युक्तौ अत्र नाम कर्तृपदमस्ति चेत् एवं कर्मपदमस्ति चेत् तत् कर्तृपदं यदि नाम कृदन्तं भवति चेत् तस्मिन् परे कर्मपदस्य षष्ट्यन्तत्वं भवति कर्मार्थे एव। அதனால कर्ता सर्वस्य लोकस्य कर्ता नाम अत्र मन्दोदरी प्रलापेपि अत्र एवं मन्दोदर्या एवं तत्र वर्णितमस्ति। रावणस्य वीर्यं यदा वर्णितं भेत्तारं क्षेत्तारं तत्र मन्दरगिरेः भेत्तारम् इत्यादि तत्र एवं वर्णनं कृतमस्ति मन्दोदरी प्रलापे। तद्वदेव अत्र सर्वस्य लोकस्य कर्ता अर्थात सर्वान् लोकान् करोति इति भावः। सर्वान् लोकान् परन्तु अत्र इतोपि नाम कश्चन विषयोऽस्ति। तृच् प्रत्ययः एवं तृन् इति कश्चन अपरः प्रत्ययः अस्ति। तृन् प्रत्यये परेपि डुक्रिञ्करण धातोः कर्ता इत्येव रूपसिद्धिर्भवति, तदा सर्वान् लोकान् कर्ता इति भवेत्। परन्तु नाम விரல பிரயோகா ஏவ எல்லா இடத்துலயும் வராது. திருச்சின்னு ஒரு பிரत्यயம் இருக்கு, திருன்னு ஒரு பிரत्यயம் இருக்கு. திருச் பிரत्यயம் கிருதந்த பிரत्यயம், திருங் பிரत्यயம் கிருதந்தம் இல்ல, அது திரு அப்படின்னு தான் எடுத்துக்கணும். அப்போ அது கர்த்தான்னா அதுவும் ரூபம் வரும். அப்படி ரூபம் வந்தாலும் அந்த இடத்துல திருங் பிரत्यயம் வரும் பொழுது சர்வான் லோகான் கர்த்தா அப்படின்னு வரும். சர்வேஷாம் லோகானாம் கர்த்தான்னு வராது. திருச் பிரत्यயமா இருந்தாதான் சர்வஸ்ய லோகஸ்ய கர்த்தா. ஏன்னா அது கிருதந்தம்னு சொல்லியிருக்காரு இல்லையோ, கர்த்தகர்மணம் கிருத்தின்னு சொல்லியிருக்காரு இல்லையோ, அதனால கிருதந்தமா இருக்கணும். கிருதந்தமா இல்ல அப்படின்னு சொன்னா அப்போ நம்ம இது எப்படி தெரிஞ்சுக்கிறது அப்படின்னா சிஷ்ட பிரயோகத்தை தெரிஞ்சு விடலாம். இப்ப தித்தியா விபக்தியே நம்ம கர்த்தான்னு பார்த்தோம்னா அது திருச் பிரத்தியம் இல்ல திருங் பிரத்தியம் மனசுல வாங்கிக்கணும். ஷஷ்டி விபக்தி வந்துருத்து கர்த்தான்னு வந்துருத்துனா அந்த இடத்துல நம்ம இது திருச் பிரத்தியம். ஆனா பிராயச திருச் பிரத்யாக ஏவ बहुलाः भवन्ति, तृन् प्रत्ययः विरलाः एव, क्वचिदेव दृश्यते। प्रयोगेऽपि तथा न। यदा सर्वे एवं नाम सम्भाषणं कुर्वन्ति मिथः तदा एवं तृच् प्रत्ययमेव सर्वे प्रयुङ्क्ते। हर्ता भारस्य च क्षितेः, क्षितेर्भारस्य इत्यनयोर्मध्ये या षष्टिः सा षष्टिः सम्बन्धा षष्टिः। क्षितेर्भारस्य भारस्य हर्ता इत्यत्र अयं नाम कर्मार्थत्वे षष्टि कर्मणि षष्टि। क्षितेर्भारस्य इत्यनयोर्मध्ये सम्बन्धः षष्टिः, भारस्य हर्ता इत्यनेन कर्मणि षष्टि। भारं हरति इति भारस्य हर्ता। एवं गोवर्धनाद्रेश्च धर्ता, गोवर्धनाद्रेश्च धर्ता, गोवर्धनाद्रिं धरति इति धर्ता।
मम भैष्मीपतिः भर्ता अत्र सम्बन्ध एव अत्र सम्बन्ध एव अस्ति भैष्मीपतिः मम भर्ता इति सम्बन्धः अतः मम इत्यत्र षष्ठी सम्बन्धषष्ठी षष्ठी शेषे इति सूत्रेण गोवर्धनाद्रेस्य धर्ता इत्यनेन कर्तृकर्मणः कृति इत्यनेन कर्मणि षष्ठी सद्यः कल्याणकर्तृ स्यात् कन्यकानां यदर्चनम् कन्यकानां बालिकानां कन्यकानां अनूढानां कन्यकानाम् अर्चनं यदस्ति पूजनं यदस्ति तत् सद्यः कल्याणकर्तृ स्यात् कल्याणकर्तृ भवेत् कल्याणं करोति इति कल्याणकर्तृ नाम नपुंसकलिङ्गे कर्तृ इति स्यात् कर्तृ इति ऋकारान्त नपुंसकलिङ्गशब्दः सद्यः कल्याणकर्तृ स्यात् कन्यकानां यदर्चनम् अतः दात्रीं तां कामितार्थानां वन्दे कात्यायनीमः नाम अम्बासु बह्वीषु कात्यायनी इति काचन अम्बिका अस्ति सा कन्यका बाला इत्युच्यते खलु बाला इति काचन अम्बा अस्ति सापि कन्यास्वरूपिणी एव खलु नाम प्रौढा अपि काचन नाम अम्बा भवति अप्रौढा अपि कन्या बाला भवति अतः कात्यायनी वृन्दावने या कात्यायनी अस्ति सा बालिका कात्यायनी अतः दात्रीं तां कामितार्थानां दात्रीं स्त्रीलिङ्गात् ईश् प्रत्ययः अत्र तृच् नाम तृच् प्रत्ययात् परं ईश् प्रत्ययः एवं दात्री इति रूपसिद्धिर्भवति कामितार्थानां दात्रीं पुनः कर्तृकर्मणः कृति इत्यनेनैव अत्र कर्मणि षष्ठी कामितान् अर्थान् ददाति इति कामितार्थानां दात्री तां कात्यायनीम् अहं वन्दे ज्येष्ठोऽसि मम पुत्राणां श्रेष्ठोऽसि च धनुष्मताम् वरिष्ठोऽसि गुणैरेवं तस्मात् प्रेष्ठोऽसि राघव राघवः श्रीरामचन्द्रं प्रति दशरथस्य वाक्यमिदं मम पुत्राणां ज्येष्ठोऽसि चतुर्षु पुत्रेषु अयं ज्येष्ठः धनुष्पतां श्रेष्ठः ज्येष्ठत्वादेव राज्यार्हः इति न धनुष्पतां श्रेष्ठः धनुष्मन्तः धनुर्वेदेषु ये श्रेष्ठाः तेभ्यः अपि परम् अयं श्रेष्ठः श्रेष्ठोऽसि धनुष्पताम् केवलम् अयं भगवान् वीर्यवान् इत्यनेनैव वा अभिषिच्यते युवराज्येन इति चेत् न वरिष्ठोऽसि गुणैः एवं वीर्ये सति गुणाभावात् सोऽपि राज्यार्हो न गुणाः बहवः भवन्ति परन्तु वीर्यं नास्ति चेत् सोऽपि राजा भवितुं नार्हति सर्वैर्गुणैर्विशिष्टः अयं भगवान् श्रीरामचन्द्रः बहवो नृपकल्याणगुणाः इत्येवं विविधैस्तैस्तैः अन्यपार्थिवदुर्लभैः शिष्टैः अपरिमेयैश्च लोके लोकोत्तरैः गुणैः इत्युक्त न्यायेन गुणैः एवं वरिष्ठः असि तस्मात् राघवा त्वं मम प्रेष्ठोऽसि अत्यन्तं प्रियतमोऽसि इति दशरथस्य वाक्यमिदम् अतः नाम यौवराज्ये दुरमुद्वहस्व इति अत्र रामायणे या प्रार्थना तदेव सर्वत्र ज्येष्ठः श्रेष्ठः वरिष्ठः प्रेष्ठः इति चतुर्षु उदाहरणेषु इष्ठन् प्रत्ययः सः प्रयुक्तः अतिशायने तमभिष्ठणौ इति सूत्रमस्ति अतिशायने तमभिष्ठणौ इति सूत्रमस्ति एवं इष्टन् प्रत्ययात् परात् ज्या इति आदेशः कृतः अतः ज्येष्ठः ज्या इत्यादेशे कृते इष्टन् प्रत्यये परे ज्येष्ठ इति रूपसिद्धि ज्येष्ठः अतिशायनं नाम किम् इत्युक्तौ प्रकर्षेण अतिशयनम् इत्येव वक्तव्यम् अयम् आर्षप्रयोगः पाणिनापि कदाचित् सूत्रेषु आर्षप्रयोगत्वम् अतिशायनम् इति न भवति अतिशयनमेव அதிசயனம் தான் இருக்கணும் பாணினி இத மாதிரி சில ஆர்ஷ பிரயோகங்களை பண்ணிருக்கார் சூத்திரங்கள்ல अतिशायनम् इत्युक्तौ निजर्थे अतिशायनम् इति स्यात् इति वयं चिन्तयामः परन्तु अत्र न अतिशये इत्यर्थः अतिशये सति तमप्रत्ययः इष्टन् प्रत्ययः भवतः प्रत्ययस्य भवतः इति सूत्रस्य तमप्रत्ययः तमप्रत्ययं वयं जानीमः खलु श्रेष्ठतमः वरिष्ठतमः
अत्र इदं वैशिष्ट्यमस्ति इष्ठन् प्रत्ययात् परं तमप्रत्ययः विधातुं शक्यते श्रेष्ठः इत्यत्र ज्येष्ठः इत्यत्र यः ज्येष्ठः इत्युक्तौ सर्वेभ्यः यः ज्यायान् स एव ज्येष्ठः तर्हि ज्येष्ठतमः इष्ठन् प्रत्ययात् परं तमप्रत्ययः विधीयते अत्र ज्येष्ठतमः श्रेष्ठतमः वरिष्ठतमः इत्यपि एवं प्रयोक्तुं शक्यते अतः यत्र तमप्रत्ययः अस्माभिः प्रयुज्यते यदा अयं तमप्रत्ययः प्रयोक्तव्यः इत्युक्तौ अतिशायने सति अतिशये अर्थे सति प्रकर्षेण यदि वयं कञ्चन नाम अस्मात् अयं वरिष्ठः अस्मात् नाम यत्र वयं तुलनां वयम् एवं कुर्मः तदैव तत्र उभयोः तमभिष्ठनोः बाधारूपेण अन्यत् किञ्चन सूत्रम् अग्रिमश्लोके उदाहृतमस्ति द्विवचन इति एवं तत् सूत्रं कथं भवति इत्युक्तौ द्विवचन विभज्योपपदे तरबीयसुनौ इति इदम् अपरं सूत्रं तस्य बाधात् नाम अस्य सूत्रस्य बाधात्वेन तत् सूत्रं प्रयुक्तम् अतः तमप्रत्ययः इष्टन् प्रत्ययः एवं तरप्रत्ययः ईयसुन् प्रत्ययः एते चत्वारोऽपि प्रत्ययाः अतिशयम् अर्थं द्योतयितुं प्रयुज्यन्ते कविभिः अतिशयं कञ्चन अर्थं द्योतयितुम् तत्र अत्र तमप्रत्ययो वा इष्टन् प्रत्ययो वा अतिशयमेव अर्थं द्योतयतः न तु तुलनां वा अथवा भेदं वा वैलक्षण्यं वा कस्माच्चन कस्यचन वरिष्ठत्वं वा न सूचयतः इमा उभावपि प्रत्यये परन्तु तरप्रत्ययौ ईयसुन् प्रत्ययौ उभौ प्रत्ययौ एतत् सर्वं कुर्वतः विशेषार्थे इष्टप्रत्ययः इष्ठन् इति प्रत्ययः भवति इष्टप्रत्ययः इति लिखितम् इष्ठ ठकारः अत्र पीडीएफ मध्ये ठकारः एव लिखितः ठक इष्ठन् प्रेष्ठः वरिष्ठः इति भवति विशेषार्थे अतिशयः इत्येव अत्र विशेषार्थः विशेषार्थे इति लिखितम् अतिशयार्थे इत्यस्मिन् अर्थे विशेषार्थे अत्र विशेषः एव खलु ज्योतिकः पुत्राणां ज्येष्ठः इति विशेषः धनुष्पदां श्रेष्ठः अयम् अतिशयः गुणैः वरिष्ठः अतः प्रेष्ठः प्रियतमः इति भावः मम प्रेष्ठासि राधे त्वं तव प्रेष्ठोऽस्मि सर्वदा अन्योन्यं सुखभावेन वरिष्ठं प्रियमावयोः कृष्णस्य वाक्यमिदं हे राधे त्वं मम प्रेष्ठासि सर्वदा तव अहं प्रेष्ठोऽस्मि अन्योन्यं सुखभावेन आवयोः प्रियं वरिष्ठमस्ति अस्ति इत्यध्याहारः सुलभतया अवगम्यते अत्र तुलना नास्ति खलु அதாவது கம்பாரிசன் இல்லை எனக்கு ஒண்ணு ரொம்ப பிடிக்கும் உனக்கு என்ன ரொம்ப பிடிக்கும் நம்மளுடைய பிரேம அதனால ரொம்ப உயர்ந்த பிரேமம் அவ்வளவுதானே இதுல துலனா இல்ல தரப்பிரத்தியமோ ஈயசுன் பிரத்தியமோ வந்தோம்னா அந்த கம்பாரிசன் வரும் இப்ப அடுத்த ஸ்லோகம் பாரு அனீயசாம் அனீயாம்சம் மஹீயாம்சம் மஹீயசாம் वरीयसां वरीयांसं वासुदेवं स्मराम्यहम् ईयसुन् प्रत्ययः अनीयस् अणु इति शब्दः अणो रणीयना महतो महीयना நீங்களா என்ன பாடுவேன் ஜகதோத்தாரணா அனோரணியான் மகதோ மகியான் வேதத்திலே இருக்கு அந்த பதங்கள் அப்படியே உபயோகம் அணியசாம் அணியாம்சம் அணுக்கள்லாம் அணுவா இருப்பார் பெருமாள் அணியசாம் அணியாம்சம் ये पदार्थाः अत्यन्तम् अनुतराः भवन्ति तेभ्यः अनुतरेभ्यः सर्वेभ्यः अपि पदार्थेभ्यः अयम् अत्यन्तम् अनुतमः अनुतरः अनीयांसम् अत्र अणु इत्यत्र कथम् ई इति किमर्थं श्रूयते इत्युक्तौ उकारस्य तत्र लोपः क्रियते अणु इत्यत्र
अणु इत्यत्र उकारं बाधित्वा ईयसुन् प्रत्यये ईयसुन् प्रत्ययः तत्र एवं प्रवर्तते अनीयस् अनीयस् नपुंसकलिङ्गे सति अनीयस् अनीयसाम् अनीयांसम् अनीयान् अनीयांसौ अनीयांसः अनीयांसम् सकारान्तः पुल्लिङ्गः अनीयसाम् अनीयांसम् महीयांसम् महीसाम् दैवतं दैवतानां च भूतानां भूतसत्तमः इति वत् दैवतं दैवतानां तत्र एवं कम्पारिसन् क्रियते खलु तदेव द्विवचन विभज्य उपपदे तरबीयसुनौ इति इदं सूत्रम् द्विवचन विभज्य उपपदे द्विवचनम् इत्युक्तौ द्वयोरर्थयोः कस्यचन नाम नाम पदार्थस्य वैशिष्ट्य द्योतनार्थं तरप्रत्ययः तरप्रत्ययः इत्युक्तौ गुरुतरः गुरुतरः इति वयं वदामः खलु ईयसुन् प्रत्यये सति गरीयः गरीयान् इति स्यात् तरप्रत्यये सति गुरुतरः रामात् कृष्णः गुरुतरः रामात् कृष्णः बलीयान् इत्यत्र नाम अत्र नाम यद्यपि उभावपि बलिनौ तदापि रामापेक्षया कृष्णस्य बलवत्तद्योतनार्थम् अत्र ईयसुन् प्रत्ययः तुलनार्थे प्रयुक्तः बलीयान् वरीयसां वरीयांसम् वरिष्ठ पदार्थेषु अयम् अत्यन्तं वरिष्ठः वरीयसां मध्ये सर्वत्र एवम् अनीयसां मध्ये अयम् अनीयांसम् महीयसां मध्ये महीयांसं वरीयसां मध्ये वरीयांसं तादृशम् अहं वासुदेवं स्मरामि प्रशंसायाम् इयस् प्रत्ययः अत्र प्रशंसार्थः भवति यद्यपि अत्र तुलना क्रियते तथापि तुलनया नाम को वा अर्थः अवशिष्यते प्रशंसा कस्यचन उभयोर्मध्ये कस्यचन प्रशंसा एव खलु अस्माभिः क्रियते रामात् कृष्णः वरीयान् इत्युक्तौ ईयसुन् प्रत्ययः प्रयुक्तः तर्हि वरीयान् इत्यनेन किं बले वरीयान् अस्तु तर्हि तत्र प्रशंसा एव खलु क्रियते अतः प्रशंसार्थे प्रशंसायाम् इयस् प्रत्ययः इयस् इत्युक्तौ अत्र प्रक्रियावस्थान्ते यः शब्दः श्रूयते तदेव अस्माकं श्रीचरणैः लिख्यते अतः ईयस् इति प्रत्ययो नास्ति ईयस्सुन् इति प्रत्ययः अत्र नकारस्य एवञ्च उकारस्य च लोपः इयस् इति श्रूयते अतः इयस् इति लिखितम् अतः ईयसुन् ईयसुन् इति सा प्रति साधनेषु च सर्वेषु भक्तिरेव गरीयसी स्त्रीलिङ्गे सति गरीयसी पुल्लिङ्गे सति गरीयान् नपुंसकलिङ्गे सति गरीयस् भक्तिरेव गरीयसी प्रेमपूर्वमनुध्यानं भक्तिरित्यभिधीयते सर्वेषु साधनेषु भक्तिरेव गरीयसी अतः भक्तिर्नाम का भक्तिरेव गरीयसी इत्युक्तं तर्हि भक्तिर्नाम का तत्र लक्षणमुच्यते इदं नारद भक्तिसूत्रे उक्तं प्रेमपूर्वम् अनुध्यानं भक्तिरित्यभिधीयते प्रेमपूर्वम् अनुध्यानमेव भक्तिः सर्वदा भगवतः ध्यानं तद्ध्यानं प्रेमपूर्वं भवति यथा यशोदायाः ध्यानं प्रेमपूर्वमासीत् राधायाः ध्यानं प्रेमपूर्वमासीत् तथा सैव भक्तिरित्युच्यते भक्तिरित्यभिधीयते भक्तिरेव गरीयसी इत्यत्र ईयसुन् प्रत्ययः साधनेषु च सर्वेषु सत्सु भक्तिरेव गरीयसी सर्वाणि साधनानि भवन्ति परन्तु भक्तिरेव गरीयसी अत्र विभागः क्रियते अतः विभज्य इत्युक्तम् अत्र तुलना न विभागः क्रियते என்ன சொல்லுமா विवेकचूडामणौ शङ्कराचार्येण समानपदौ प्रयुज्यते मोक्षसाधनसामग्र्यां भक्तिरेव गरीयसी भक्तिरेव गरीयसी एवं स्वस्वरूपानुसन्धानं भक्तिरित्यभिधीयते एवं तदेव श्रूयते एवं तदेव सत्यम् एवं तदेव मोक्षसाधनसामग्र्यां भक्तिरेव गरीयसी अत्र सामग्री इत्युक्तौ समूहः तत्र नाम सम्भाराः तदर्थं नाम द्रव्याणि पदार्थाः
सामग्र्यां पश्य तत्रापि सप्तमी प्रयुक्ता मोक्षसाधन सामग्र्यां भक्तिरेव गरीयसी अर्थात् नाम तदेव स एव अर्थः अत्रापि तत्र स्वस्वरूपानुसन्धानं भक्तिरित्य विधीयते इत्युक्तम् अत्र स्वस्वरूपानुसन्धानमपि नाम प्रेमपूर्वाधारितं स्यात् चेत् तर्हि तदेव स्वस्वरूपानुसन्धानम् इति प्रेमपूर्वमनुध्यानं भक्तिरित्य विधीयते विवेकचूडामणौ खलु विवेकचूडामणौ आमाम् अरे सम्यक् सम्यक् सर्वेभ्यः साधनेभ्यश्च वरीयो नाम कीर्तनम् वासुदेवेति कृष्णेति वदेत् सर्वत्र सर्वदा एवम् अत्र तुलना क्रियते ईयसुन् प्रत्ययस्य तुलनार्थे ईयसुन् प्रत्ययः सर्वेभ्यः साधनेभ्यः अपादानात् अपादानार्थात् तस्मात् अयं वरिष्ठः इतिवत् वरीयो नाम कीर्तनं वरीयस् वरीयस् तथा सति नाम नकारे परे ओ इति श्रूयते वरीयो नाम कीर्तनम् इति भवति वरीयः वरीयसी वरीयांसि इति स्यात् अतः किं कर्तव्यं सर्वदा सर्वत्र यत्र क्वापि वयं गच्छामः तत्र वासुदेवेति कृष्णेति वदेत् नाम संकीर्तनं कर्तव्यम् इति भावः यशस्वी चेत् तदनन्तरं विनिप्रत्ययः विधीयते अस्तु एतावता उपसंहरामः अग्रिमकक्षायां पठिष्यामः हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं त्वेमिदं सद्गुरुं भजे राधे कृष्ण